नमस्करोमि। स्वागतमत्र भवतां सर्वेषामपि विदुषां संस्कृत प्रेमिणां अपि च अवसरे अस्मिन् अत्र समवेतानां सर्वेषां आदरणीयानां महानुभावानां। अहं बलदेवानन्दसागरः। भवन्तः जानन्ति यत् जगति एकमात्रं संस्कृतदैनिकपत्रं सुधर्मा इत्यस्य संस्थापक संपादकस्य विद्यानिधेः आचार्यस्य वरदराज अयंगार्य महाभागस्य शतमानोत्सवः साम्प्रतं मैसूरुनगरे आयोज्यते। अवसरेऽस्मिन् अत्र मया आगन्तव्यम् आसीत्, परम् अन्यकार्येषु व्यापृतोऽस्मि इति कृत्वा केवलं ध्वनिदृश्याङ्कनमाध्यमेन अत्र समुपस्थितोऽस्मि। मया केवलम् एतदेव कथनीयं यत् सौभाग्येन अहम् अयंगार्यमहोदयेन साकं साक्षात् सम्भाषणं साक्षात् मेलनं कृतवान् इति कृत्वा तस्य जीवनस्य कार्याणां च स्मृति साम्प्रतं मम मनसि स्फुरन्ति इति। किं कथयामि, यदा आकाशवाणीतः संस्कृतवार्ताप्रसारणम् आरब्धं प्रायेण 50 वर्षेभ्यः प्राक्, तदा सुधर्मायां अयंगार्यमहोदयेन अनेकविधं लिखितमासीत्, स्वीयप्रसन्नता प्रकटिता आसीत्। यतोहि तत्पूर्वम् आकाशवाणीतः संस्कृतवार्ताप्रसारणं तु 1974 वर्षे 1974 जून मासस्य 30 दिनाङ्के एतत् प्रसारणम् आरब्धम्। तत्पूर्वम् अयंगार्यमहोदयेन प्रधानमन्त्रिणं प्रसारणमन्त्रिणं राष्ट्रपतिमहोदयं लिखित्वा अनेकवारं सुधर्मपत्रिकायां प्रकाशस्य निवेदनं कृतम् आसीत् यत् आकाशवाणीतः नूनं प्रतिदिनं संस्कृतवार्ताप्रसारणं स्यात् इति। भवतु, तत्तु जातं, परं तदनन्तरं तैः कथितमासीत् यत् दूरदर्शनादपि संस्कृतवार्ताप्रसारणं स्यात् इति। भवतु, एतत् सर्वं जातं, परं दैनिकसंस्कृतवार्तापत्रस्य प्रकाशनं अतितरां दुष्करम् इति भवन्तः सर्वे जानन्ति। तत् कार्यं 25 वर्षेभ्यः प्राक् अयंगार्यमहोदयेन कृतं। तत्कृते ते सर्वदेव संस्कृतपत्रकारिता जगति पूज्याः मान्याः आदरणीयाः आद्याः सम्पादकाः इति कृत्वा सत्करिष्यन्ते इति मन्ये। अपि च तेषां देहत्यागानन्तरं सम्पत्कुमारमहोदयस्य जीवनसङ्गिन्या भगिन्या जयलक्ष्मीमहाभागया मिलित्वा एतत् दुष्करं कार्यं निर्बाधं प्रवर्तितं। तदर्थं भारतीयप्रशासनेन एतौ पद्मश्रीपुरस्कारेण सभाजितौ स्तः, परं तदपि कार्यमेतत् अतीव कठिनम्। साम्प्रतं नागराजरावमहोदयः, सत्यनारायणमहोदयः, अन्येपि भ्रातरः विद्वांसः अत्र साहाय्यं कुर्वन्ति, परं संस्कृतज्ञाः व्यावहारिकसाहाय्यम् आर्थिकसाहाय्यं सुधर्मायाः कृते अनेकविधसाहाय्यं कर्तुं पारयन्ति, ते कुर्वन्तु इति मम निवेदनम्। अपि च शतमानोत्सवोऽयं सर्वेषां कृते प्रेरणास्पदं स्यात्। ये युवानः संस्कृतपत्रकाराः तेषां कृते संस्कृत दैनिकवार्तापत्रं सुधर्मा नूनं प्रेरणादायि स्यात्। संस्कृतभारती अनेकविधं कार्याणि कुर्वन्ति एव। संस्कृतसम्भाषणसन्देशः अपि साम्प्रतं जगति संस्कृतस्य कृते आदर्श रूपिणी संस्कृतपत्रिका वर्तते, परं दैनिकवार्तापत्राणि इतः परमपि प्रकाश्यानि इति अस्माकम् अभिलाषः। तदर्थं वयं सर्वे मिलित्वा कार्याणि करवाम चेत् एतत् नूनं शक्यमस्ति। अवसरेऽस्मिन् अहम् अत्र समवेतेभ्यः उपस्थितेभ्यः सर्वेभ्यः सादरं सविनयं शुभं कामये। अपि च सुधर्मापत्रिकायाः कृते अपि अनेकविधानि मङ्गलवचांसि व्याहरामि। धन्यवादः, नमस्कारः।